Hi, good evening to all viewers. Today, I'm happy to present you my 50th uh, performance. This is my favorite uh, Dakshinamurti Stotram. I'm performing you. Please do support me. विश्वं दर्पणदृश्यमाननगरी तुल्यं निजान्तर्गतं पश्यन्नात्मनि मायया बहिोद्भूतं यथा निद्रया यः साक्षात् कुरुते प्रबोधसमये स्वात्मानमेव तस्मै श्रीगुरुमूर्तये न महिदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये न महिदं श्रीदक्षिणामूर्तये बीजशान्तरिवाङ्कुरो जगदिदं प्राङ्निर्विकल्पं पुन माया कल्पितदेशकालकलनावैचित्रचित्रीकृतं मायावीव विजृम्भयच्चपि महायोगी वय स्वेच्छया तस्मै श्रीगुरुमूर्तये न मयितं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये न मयितं श्रीदक्षिणामूर्तये यस्वैव स्फुरणं सदात्मकमसत्कल्पाधगं भासते साक्षात् वेदवचसायो यो बोधयच्च श्रितान् यत् यत्साक्षात्करणाद्भवेन पुनरावृत्तिर्भवाम्भोनिधौ तस्मै श्रीगुरुमूर्तये न इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये न इदं श्रीदक्षिणामूर्तये नानाचिद्रघटोधरस्थितमहादीपप्रभास्वरं ज्ञानं यस्य तु चक्षुरादिकर्णद्वारा बहिस्पन्दते जानामीति तमेव भान्त मनुभाते तत्समस्तं जगत् तस्मै श्रीगुरुमोतये न मयितं श्रीदक्षिणा मोतये तस्मै श्रीगुरुमोतये न मयितं श्रीदक्षिणा मोतये देहं प्राणमपि इन्द्रियाण्यपि चलां बुद्धिं च शून्यं विदु श्रीबालान्धजडोपमास्त्वहमिति भ्रान्ता भृशंवादिना मायाशक्तिविलासकल्पितमहाव्यामोहसंहारिणे तस्मै श्रीगुरुमूर्तये न मयितं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये न मयितं श्रीदक्षिणामूर्तये राहुग्रंस्तदिवाकरेन्दुसदृशो माया समाच्छादनात् सन्मातृकरणोपसंहरणतो यो भूत् सुषुक्त पुमान् प्रागस्वाप्समिति प्रबोधसमये यः प्रत्यभिज्ञायते तस्मै श्रीगुरुमूर्तये न इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये न म इदं श्रीदक्षिणामूर्तये बा्यावाग्रता दिशु तथा सर्वास्वस्थास्वी वृत्ता स्वुवर्तमहिचंतुर तम सदा भजतां यो भजताद्रया भद्रया तस्मै श्रीगुरुमूतये न मयितं श्रीदक्षिणा मोतये तस्मै श्रीगुरुमूतये न मयितं श्रीदक्षिणा मोतये विश्वं पश्यति कार्यकारणतया स स्वामि सम्बन्धत शिष्याचार्य तथा पितृपुत्रध्याम भेदता स्वप्ने जागृति पुरषो मैपरिभ्रमित तस्म श्रीगुरूमूर्त नई दीदिमूर्त तस्मै श्रीगुरुमूर्तये नमयितं म इदं श्रीदक्षिणामूर्तये भूरं भाष्य न लोनिलोम्बरमहर्नाथो हिमां सुपुमान् इच्चा भातिचराचरात्मकमिदं यश्वैव मोत्यष्टकं नान्यत्किञ्चन विद्यते विमृशतां यस्मात् परस्माद्भिभो तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणामूर्तये तस्मै श्रीगुरुमूर्तये नम इदं श्रीगुरुदक्षिणामूर्तये सर्वात् पद्ममिति स्फुटीकृतमिदं यस्मादमुष्मिंस्तवे तेनाशवनादमनना चास्तसकर्तना सर्वात्मिभूतिसहत श्यादीश्वर स्वतः तस्म सिन परिणत चैश्वर्यम व्याहत तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणा मूतये तस्मै श्रीगुरुमूर्तये नम इदं श्रीदक्षिणा मूतये यू